आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणश्रीनिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणचिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम् पञ्चशरशास्त्रबोधनपरमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेरैकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरमैदम्पर्यं चकास्ति निगमानाम् श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयामाद्यामारूढयौवनाटोपाम् आगमवतंसकलिकामानन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरशृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेरादिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवमाम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिरादिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसमरुणिमसर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहामङ्कुरितो रोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीमद्राक्षं काञ्चिदद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चीमनो मे मनसिज साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीमिन्दुमयीं
मयीमम्बामनुकम्पमादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्थरहसिते शातामध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसीं निशाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायास्तरुणिमसर्वस्वमाद्यमद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविधसीं निकम्पायाः अद्राक्षमात्तयौवनमभ्युदयं कञ्चिदर्धशशिमौलेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिकं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनमादिममारुण्यभेदमाकलये उररीकृतकाञ्चिपुरीमुपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीमुत्सवलहरीमुपास्महे शम्भोः एण शिशुदीर्घलोचनमेणः परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितमेवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्चीमयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुर्वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषिकाञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्ष्ये महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दम् कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसम्भारैः अङ्कितकचेन केनचिदन्धङ्करणौषधेन कमलानाम् अन्तःपुरेण शम्भोरलङ्क्रिया कापि कल्प्यते काञ्च्याम् ऊरीकरोमि सन्ततमूष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनमुर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकमङ्कालङ्कारमेकचूतपतेः
आलोके महि कोमलमागमसल्लापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चितशिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकि मूलधनम् लोलहृदयोऽस्मि शम्भोर्लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैर्मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैर्मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पूरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षि बाधाकरीं भवाब्धेराधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तः शशधरकलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठीनिलयां वलयाङ्कसुन्दरीमम्बाम् शर्वादिपरमसाधकगुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिमगर्वायास्मै समर्प्यते हृदयम् समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्नु तादात्म्यम् जन्तोस्तव पदपूजनसन्तोषतरङ्गितस्य कामाक्षि बन्धो यदि भवति पुनः सिन्धोरम्भः सुबम्भ्रमीति शिला कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिरचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समम् श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्ठम् कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटिकामाक्षि मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षीम् अधिकाञ्चिकेलिलोलैरखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसमशमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्
अनुमितकुचकाठिन्यामधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजे तामानङ्गब्रह्मतत्त्वबोधशिराम् ऐक्षिशिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीमाब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलामाद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयम् पञ्चशरीयं शम्भोर्वञ्चनवैदग्ध्यमूलमवलम्बे परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पितपदशिल्पां तां नमामि कामाक्षीम् आदिक्षन्मम गुरुराडादिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्ठचापदण्डां नेदिष्ठामेव कामपीठगतां तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडध्वारण्यं दरदलितकुसुम्भसम्भृतारुण्यं कलये नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमानामतुलां करवाणिपारणामक्ष्णोः आनन्दपाकभेदामरुणिमपरिणामगर्वपल्लविताम् बाणश्रीनिपाशकार्मुकपाणिममुं कमपि कामपीठगतम् एणधरकोणचूडं शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैर्बिम्बाधरचुम्बिमन्दहासमुखी संबाधकरी तमसामम्बा जागर्ति मनसि कामाक्षि मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम् रक्ष्योऽस्मि कामपीठीलासिकया घनकृपाम्बुराशिकया
श्रुतियुवति कुन्तलीमणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्ध्निस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीम् पुरमथनपुण्यकोटी पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटी विहरतु करुणा विपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितमवलम्बितमधिकं पातटममेयमस्माभिः प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं कमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनि कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवति मालिनि महेशचालिनि काञ्चीखेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवनु तरुणिमोन्मेषः कामाक्षि शूलपानेर्कामागमसमययज्ञदीक्षायाम् वेतण्डकुम्भडम्बरवैतण्डिककुचभरार्तमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पामनुकम्पाकूलमस्मदनुकूलाम् परिचितकम्पातीरम् पर्वतराजन्यसुकृतसन्नाहम् परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम् दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्रीचतुरिमपाको न चक्षमे मातः मदजलतमालपत्रा वसनितपत्रा करादृतखनित्रा विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधेऽम्बभैरवमण्डलिनी श्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतबहुसर्गा ससिंहसंसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणचलद्वेतण्डा समरोद्दण्डा धृतासुरशिखण्डा देवि कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये
दर्वीभरितेन भक्तपूरेण गर्वीमकिञ्चनार्तिं खर्वीकुरुषे त्वमेव कामाक्षि। ताडितरिपुपरिपीडनभयहरणनिपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षि। स्मरमथनवरणलोला मन्मथहेला विलासमनिशाला कनकरुचिचौर्यशीला त्वमम्बबाला कराब्जधृतमाला। विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची। कुङ्कुमरुचिपिङ्गमसृक्पङ्किलमुण्डालिमण्डितं मातः जयति तव रूपधेयं जपपटपुस्तकवराभयकराब्जम्। कणकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षि शीलये त्वां कपालशूलाभिरामकरकमलां। लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्चीसीमां च केऽपि कामाक्षि। जलधिद्विगुणितहुतबह दिशादिनेश्वरकलाश्विनेयदलैः नलिनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलममलम्। सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीमारोहन्त्यम्ब केऽपि तव कृपया। अन्तरपि बहिरपि त्वं जन्तुततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानम्। कलमञ्जुलवागनुमितगलपञ्जरगतशुकग्रहौत्कण्ठ्यात् अम्बरदनाम्बरन्ते बिम्बफलं शम्बरारिणान्यस्तम्। जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे। आर्याशतकं भक्त्या पठतामार्या कृपाकटाक्षेण निस्सरति वदनकमलाद्वाणी पीयूषधोरणी दिव्या। हरिः ओम्। श्रीजगदम्बार्पणमस्तु।